ॐ रं रमाय नमः। स्मरामि रामं रघुवंशकेतुं भजामि पाथोनिधिबद्धसेतुं जनामि रामं जगदेकहेतुं नमामि रक्ष कुलधूमकेतुं स्मरामि रामं भवकर्णधारं भजामि वैवस्वतभीतिवारं जानामि रामं जगदेकसारं नमामि वक्षो धृतरत्नहारं स्मरामि रामं नरनाथबालं भजामि भिन्नो न सप्ततालं जनामि रामं जगदेकपालं नमामि सञ्छेदितमोहजालं स्मरामि रामं धनुषाभिभन्तं भजामि दुर्बादलकान्तिकान्तं जनामि रामं सदयं नितान्तं नमामि राजीवदृशप्रशान्तं स्मरामि रामं हृतसर्वतापं भजामि खण्डीकृतसर्वचापं जानामि रामं प्रबलप्रतापं नमामि विध्वंसितसर्वपापं स्मरामि रामं विधिशम्भुनम्यं भजामि वाचा मनसोऽप्यगम्यं जानामि रामं जगदेकरम्यं नमामि निर्हेतुकभक्तिगम्यं स्मरामि रामं श्रुतिभाविचेयं भजामि सीतापतिं प्रमेयं जानामि रामं त्रिपुरारिरोयं नमामि योगीन्द्रमनोनिधेयं स्मरामि रामं भजतोभिरामं भजामि शोकातिजयोपरामं जानामि रामं विपदां विरामं नमामि रामं नियतो विरामं। रामाष्टकमिदं नित्यं रामनाम समन्वितं समयेदाशवं सर्वं श्रीसन्ध्यां पठतं नृणाम् इति श्रीरामाष्टकस्तोत्रं सम्पूर्णं। हरिः ओम्।